द्वादशदशकं दशकं 12 वराह अवतारः। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके। कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेव कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तित्। हा हा विभो जलमहन् न्यपिबं पुरस्तात् अद्यापि मज्जति महि किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं ततोऽस्य नासापुटात् समभवः शिशुकोलरूपी। अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽस्थकुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति धातरी शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम्। तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणध्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम्। ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालाधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिधूर्णदक्ष्णा स्तोतृन्मुनीन् शिशिरयन्नवते स्थितत्वम्। अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गलकुलं कलुषोर्मिमालम् आवेश्य भीषणरवेन रसातलस्तान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम्। दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटीर्विभो त्वम् आपातुकान् अविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधाः सलीलम्। अभ्युद्धरन्नथ धरां दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलात् जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात्। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।